नमो नमः। प्रिय विद्यार्थिनः, भवतां सर्वेषाम् अस्यां कक्षायां सुस्वागतम्। अधुना वयं प्रवेशिकाकक्षायै स्वीकृतं पुस्तकं काव्यकौमुदी इत्यस्य प्रथमं पाठं पठामः। अद्य अस्माकम् अध्यापनबिन्दुः अस्ति त्रिविध आहारः। त्रिविध आहारः भवन्ति। तत्र प्रथमम् आहारः अस्ति सात्विक आहारः, द्वितीय आहारः अस्ति राजसिक आहारः, तृतीय आहारः अस्ति तामसिक आहारः। इदानीं वयं सर्वप्रथमं सात्विक आहारं पठामः। श्लोकः अस्ति यत्र अस्मिन् श्लोके अनुष्टुप् छन्दो वर्तते। इदानीं वयं श्लोकस्य सस्वरवाचनं कुर्मः। आयुषत्वबलारोग्य सुखप्रीतिविवर्धना रस्या स्निग्धा स्थरा हृद्या आहारा सात्विकप्रिया। अस्मिन् श्लोके सात्विक आहारस्य स्वरूपं तत्कार्यं च वर्णनम् अस्ति। अर्थात् सात्विक आहारस्य स्वरूपं किमस्ति तथा तस्य कार्यं किमस्ति इति वर्णनम् अस्ति। इदानीं पदच्छेदं कुर्मः। पदच्छेदस्य तात्पर्यं पदविभाजनं भवति, अर्थात् सन्धियुक्तपदानां पृथक्करणम्। अत्र आयुः, सत्व, बल, आरोग्य, सुख, प्रीति, विवर्धना, रस्या, स्निग्धा, स्थिरा, हृदया, आहारा, सात्विक, प्रिय इति अत्र पदविभाजनकरणे पदच्छेदीकरणे काठिन्यं नास्ति, यतोहि अत्र प्राय पृथक् पृथक् पदानि सन्ति। इदानीम् अन्वयं कुर्मः। अन्वय इति शब्दस्य अर्थः भवति तार्किक क्रमः, अर्थात् तर्कपूर्णक्रमः। आयुः, सत्व, बल, आरोग्य, सुख, प्रीति, विवर्धना, रस्या, स्निग्धा, स्थिरा, हृदया, सात्विक, प्रिया इति अत्र पूर्वं योजनीयं। तत्पश्चात् आहारा सन्ति इति पृथक्तः। अत्रापि काठिन्यं नास्ति, यतोहि यः क्रमः श्लोके अस्ति प्राय तदेव सैव क्रमः अन्वये उपस्थापनं करणीयम्। व्याख्यां पश्यामः। व्याख्या इति शब्दस्य अर्थः भवति विशेष कथनं। ख्याप्रकथने धातुः अस्ति, अतः अत्र आयु इति शब्दस्य अर्थः भवति वयः, जीवनकालः। आयु इति शब्दस्य अर्थः भवति जीवनकालः अथवा वयः। इति प्राप्नोति सर्वान् इति आयु। सत्व अर्थात् बुद्धि, बलम अर्थात् शक्ति, आरोग्यम इत्युक्ते रोग अभावा, निरोगिता, सुखम अर्थात् इंद्रिय अनुकूल विद्यम। सुखम इति शब्दस्य अर्थः इंद्रिय अनुकूल विद्यम, अर्थात् यह परिणाम सुख अनुकूल भवेत्, इंद्रिय अनुकूल भवेत्, तदा कार्ये अस्माकं कृते सुखं ददाति। यदि कार्यस्य परिणामः इंद्रिय अनुकूलं नास्ति, तदा तदेव कार्यं दुःखं ददाति। अतः सुखम नाम किं? सुख नाम इंद्रिय अनुकूलत्वं। प्रीति विवर्धना अर्थात् स्नेहवर्धका। रस्यः रसपूर्णः रसयुक्तः, स्निग्धः स्नेहयुक्तः, स्थिरा दृढ़ अथवा सुदृढ़, हृदया मनः प्रिया मनोहरः, सात्विक प्रियः सात्विक प्रकृतियुक्तानां जनानां कृते रुचिकरा। ये सात्विकाः सन्ति तेषां कृते रुचिकराः। अत्र चतुर्थी तत्पुरुष समासः अस्ति सात्विक प्रियः रुच्यार्थानां प्रीयमाणः इति सूत्रेण। आहार इति शब्दस्य अर्थः भवति खाद्यपदार्थाः, भोज्यपदार्थाः वा सन्ति। भावार्थं पश्यामः। लोके मनुष्याणाम् आयु, बुद्धि, बल, सुख, प्रीति एतेषां
गुणानाम् अभिवर्धका आहारा सात्विका सन्ति। सात्विक आहारेण शरीरम् अरोगं भवति, मनसि प्रसन्नता शान्तिश्च प्रादुर्भवति, अंतःकरणं च निर्मलं भवति। सात्विक आहारेण पुरुषः निरोगी दीर्घायुश्च भवति। अस्य श्लोकस्य अयं भावः अस्ति यत् सात्विक आहार केषां गुणानाम् अभिवर्धकः। अस्य प्रश्नस्य उत्तरं भवति आयु बुद्धि बल सुख प्रीति एतेषां गुणानाम् अभिवर्धकः सात्विक आहारः भवति। सात्विक आहारेण किं भवति? सात्विक आहारेण शरीरम् अरोगं भवति, मनसि प्रसन्नता शान्तिश्च प्रादुर्भवति, अंतःकरणं च निर्मलं भवति। सात्विक आहारेण पुरुषः निरोगी दीर्घायुश्च भवति। अतः अस्य प्रश्नस्य उत्तरमपि अत्रतः सात्विक आहारेण किं भवति? सात्विक आहारेण शरीरम् अरोगं भवति, मनसि प्रसन्नता शान्तिश्च प्रादुर्भवति, अंतःकरणं च निर्मलं भवति। सात्विक आहार केषां गुणानाम् अभिवर्धकः अस्ति? आयु बुद्धि बल सुख प्रीति एतेषां गुणानाम् अभिवर्धकः। इदानीं व्याकरणात्मक टिप्पणीं पश्यामः। आयु इति शब्दस्य इति शब्दः इण् धातुः उण् प्रत्ययः अस्ति तथा प्रथमविभक्तौ एकवचने सुप्रत्ययः भवति। एवं प्रकारेण आयु इति शब्दः निष्पन्नः भवति। आरोग्यम् इति आरोग्यपदमस्ति, भावेस्य प्रत्ययः भवति तथा आरोग्यं भवति। अन्यश्लोकं राजसिक आहारस्य श्लोकं पश्यामः। अत्रापि अनुष्टुप् छन्दो वर्तते। सस्वरवाचनं कुर्मः। कटु अम्ल लवणात्युष्ण तीक्ष्ण रुक्ष विदाहीन आहारा राजसस्येष्टा दुख शोक कामया प्रदा। अत्र अस्मिन् श्लोके राजसिक अर्थात राजस आहार विषयकं वर्णनम् अस्ति। इदानीं पदच्छेदं पश्यामः, पदविभाजनं कुर्मः। कटु अम्ल इति अत्र यणसन्धि अस्ति, लवण तत्पश्चात् दीर्घसन्धि अस्ति, अत्युष्ण तीक्ष्ण रुक्ष विदाहीन आहार अर्थात राजसस्य आहार तत्पश्चात् राजसस्य इष्टः दुख शोक आमय प्रदा इति अत्र दीर्घसन्धि अस्ति। एवं प्रकारेण पदविभाजनं तत्पश्चात् अन्वयं कुर्मः। अत्र अन्वये काठिन्यं नास्ति, यतोहि प्राय क्रमानुसारम् एव पदानि सन्ति। अतः कटु अम्ल लवण अत्युष्ण तीक्ष्ण रुक्ष विदाहीन आहार राजसस्य इष्टः दुख शोक आमय प्रदाः सन्ति इति। इदानीं व्याख्यां पश्यामः। कटु इति शब्दस्य अर्थः भवति तीक्ष्णः, अम्ल इति शब्दस्य अर्थः भवति रसविशेषः, लवणम् इति शब्दस्य अर्थः भवति सैन्धवम्, अतिउष्ण शब्दस्य अर्थः भवति संतप्तम् अर्थात अतीव संतप्तम्, तीक्ष्णः इति शब्दस्य अर्थः भवति उत्तेजकः, रुक्ष इति शब्दस्य अर्थः भवति कर्कशः, विदाहीन अर्थात दाहकारकः, प्रज्वालकः। आहारा इति शब्दस्य अर्थः भवति भोज्य पदार्थः। राजसस्य रजोगुण युक्त पुरुषस्य, राजसः इति शब्दस्य अर्थः भवति रजोगुण युक्त पुरुषस्य, इष्टः अर्थात प्रिय। दुख शोक कामय, दुख शोक कामयः प्रदा अर्थात दुख चिंता रोग प्रदायकः सन्ति। दुख शोक कामय प्रदा इति शब्दस्य अर्थः भवति दुख चिंता रोग प्रदायकः सन्ति इति योजनीयम्। भावार्थं पश्यामः। लोके त्रिविधाः आहारा प्रसिद्धानि सन्ति, तेषु त्रिविधेषु आहारेषु कटु अम्ल सैन्धवम् अत्युष्ण तीक्ष्ण दाहोत्पादकाः आहारा राजसिकाः सन्ति। एते आहारा दुख चिंता रोग प्रदायकाः सन्ति। श्लोकस्य
भावार्थ अयम् अस्ति यत् अस्मिन् संसारे अथवा अस्मिन् लोके त्रिविधाः आहाराः प्रसिद्धाः सन्ति। तेषु आहारेषु कटु अम्ल सैन्धव अत्युष्ण तीक्ष्ण दाह उत्पादकाः आहाराः ये सन्ति ते राजसिकाः भवन्ति। राजसिक आहारा किं करोति? राजसिक आहारा किं कुर्वन्ति? राजसिक आहारा दुख चिंता रोग प्रदायकाः भवन्ति। एवं प्रकारेण व्याकरणात्मक टिप्पणीं पश्यामः। आहारा आ उपसर्ग अस्ति, ह्री धातु अस्ति, घे प्रत्यय अस्ति, बहुवचने जस्। प्रददातीति प्रदः ते प्रदः बहुवचने अस्ति। यथा जलं ददातीति जलद भवति, ऐसे प्रददातीति प्रदः ते प्रदः। अधुना तृतीयं श्लोकम् अर्थात तामसिक भोजनस्य श्लोकं पश्यामः। अत्रापि अनिष्टुप् छन्दो वर्तते। यातयामं गतरसं पूति परिश्रुतं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम्। अत्र प्रसंगः अस्ति यत् अस्मिन् श्लोके तामस आहार विषयकं वर्णनम् अस्ति। पदच्छेदं पश्यामः। यातयामं गतरसं पूतिः परिश्रुतं च यत् उच्छिष्टम् अपि च अमेद्यम् इति अत्र दीर्घसन्धिः अस्ति, अतः विभाजनं करणीयं। भोजनं तामस प्रियम्। अन्यत्र प्रायसन्धिः नास्ति, अत्र वर्णमेलनम् अस्ति उच्छिष्टं प्लस अपि। तदनन्तरम् अन्वयः तर्कपूर्णक्रमः। सर्वप्रथम अत्र यत् इति उपस्थापनं करणीयं, तदनन्तरं च, तत्पश्चात् भोजनस्य प्रसंगः अस्ति, अतः भोजनं। तत्पश्चात् यातयामं गतरसं पूतिः परिश्रुतम् उच्छिष्टम् अमेद्यं च अपि अस्ति तद्भोजनम्। एतत् पृथक्तः योजनीयं, तामसप्रियं भवति। अधुना व्याख्यां पश्यामः। यातयामम् अर्थात इत्युक्ते अर्धपक्वम् अर्थात पूर्णपक्वं नास्ति। गतरसम् अर्थात रसशून्यम्। पूति अर्थात दुर्गंधयुक्तम्। परिश्रुतम् अर्थात पूर्वदिवसे निर्मितम्। उच्छिष्टम् अर्थात अवशिष्टम्। हिंदी भाषायां झूठा इति अपि कथ्यते। अमेद्यम् अर्थात अपवित्रम्। न मेद्यम् अमेद्यम् अर्थात न पवित्रम् अपवित्रम् इति अत्र नैतत्पुरुषसमासः अस्ति। चापि अर्थात तथापि। अस्ति तद्भोजनं तामसप्रियं तामसिक जनानां कृते रुचिकरं भवति। अत्र चतुर्थी तत्पुरुषसमासः अस्ति। तामसिकेभ्यः प्रियम्। एवं प्रकारेण व्याख्या जाता। अधुना भावार्थं पश्यामः। लोके यद् भोजनम् अर्धपक्वं रसरहितं दुर्गन्धयुक्तं गतदिवस अवशिष्टम् अस्वीकृतम् अपवित्रं च भवति तदेव भोजनं तामसिक जनानां कृते रुचिकरं भवति। यः पुरुषः यादृशम् अन्नं खादति तस्य स्वभावोऽपि तादृशं भवति। अतः एवं विधं भोजनं सर्वथा सर्वे परित्यजेयुः। श्लोकस्य अर्थः अयम् अस्ति यत् तामसिक भोजनं कीदृशं भवति। तामसिक भोजनम् अर्धपक्वं रसरहितं दुर्गन्धयुक्तं गतदिवस अवशिष्टम् अस्वीकृतम् अपवित्रं च भोजनं तामसिक भोजनं भवति। अयं भोजनः इदं भोजनं केषां कृते प्रियः भवति? तामसिक जनानां कृते प्रियः भवति। किं करोति? तत् अथवा तामसिक भोजनं करणीयम् अथवा न करणीयं। तामसिक भोजनं प्राय न करणीयम् एव। यतोहि मनुष्य यादृशम् अन्नं खादति तस्य स्वभावोऽपि तादृशमेव भवति। अतः एवं प्रकारेण भोजनं सर्वथा सर्वे परित्यजेयुः। अस्य पाठस्य अनन्तरम् अभ्यासप्रश्ने प्राय आहारस्य वर्णनं नास्ति,
राजसिक दानं तामसिक दानं सात्विक दानम् इति वर्णनमस्ति। अतः तत्र आहारः इति करणीयः। प्रश्नस्य उत्तरं प्रदाने तत्र आहारेषु तेषाम् उत्तरम् अस्ति। पुनः कक्षायां मिलामः। धन्यवादः।